ॐ श्री महावाराह्यै नमः। ॐ श्री वाराही द्वादश नामावली। ॐ पञ्चम्यै नमः। ॐ दण्डनाथायै नमः। ॐ सङ्केतायै नमः। ॐ समयेश्वर्यै नमः। ॐ समयसङ्केतायै नमः। ॐ वाराह्यै नमः। ॐ पौत्रिण्यै नमः। ॐ शिवायै नमः। ॐ वार्ताल्यै नमः। ॐ महासेनायै नमः। ॐ आज्ञाचक्रेश्वर्यै नमः। ॐ अर्किन्यै नमः। इति श्री वाराही द्वादश नामावली सम्पूर्णम्। If you like this video, please do like, share and subscribe. Thank you.